ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. శుక్లాంబరధరం విష్ణు శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరః. గురుః సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. सरस्वती नमस्तुभ्यं वरदे कामरूपिणी. विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा. ध्यानं पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधा सहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. ओम नमो भगवते वासुदेवाय. ओम श्री कृष्णाय परब्रह्मणे नमः. अथ श्रीमन्नारायणीयं प्रथमं दशकं श्री भगवन्महिमानुवर्णनम्. सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्याम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम्. अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्. एवं दुर्बल्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्. एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्ये निःशेषात्मनमेनं गुरुपवनपुराधीशमेष्ट्राय मेवाश्रयामः. सत्वै यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्. तत्स्वच्छत्वाद्यदत्यादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते. निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा. कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्. निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले. तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमा विभवाकुण्ठवैकुण्ठरूपम्. तत्ते प्रत्यग्रधाराधर ललितकला यावलीकेलिकारं लावण्यसैकसारं सकृतिजनदृशां पूर्णपुण्यावतारम्. लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ. कष्टाते सृष्टिचेष्टा बहुतर भवकेधावः जीवभाजा इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने. नोच्चे जीवाः कथौ वा महदुरतरमिदं त्वद्वपुश्चिद्रसार्द्रं नेत्रैश्चोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरे रमेरन्. नम्राणां सन्निधत्ते
सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रम् वितरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रं तं शक्रवाटे द्रुममभिलषति व्यर्थमर्त्युर्वजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं तैयुच्चैरारमन्तिः प्रतिपदमधुरे चेतनास्फीतभाग्याः पञ्चात्मा रामये वेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिल विदसिना क्वापिते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्चब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवान् महिमानुवर्णनन् नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धि किरीटमूर्ध्वतिलकः प्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितो लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौवनमाल्यहारपटलः श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहा रत्नाङ्गुलीयाङ्कितः श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्चिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् पुष्णाति विष्णो विभो तत्तादृङ् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन् नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयाद चापलबलात् चापल्य वार्थोदभूत् लक्ष्मीस्तावकरामणीयकहृतै वेयं परेष्वस्तिरेत् तस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः प्रस्तावदत्तादरा एवं भूतमनोज्ञता न वसुधा निष्यन्द सन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयाद् पुरुषोत्तमतरो योगीश्वरैर्गीयते
सौन्दर्यैकरसात्मके त्वयि खलु प्रेमः प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्य रमावल्लभा निष्कामन्यतः स्वधर्मचरणं यत्कर्म योगाभिधम् तद्धूरेत्यपलय्यदोपनिषदज्ञानोपलभ्यं पुनः तत्त्वो व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान् न्याचर्य निर्यन्मलाः बोधे भक्तिपतेऽथवाप्युचितता मायान्ति किन्तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तार्द्रात्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलः प्रबोधपदवी मक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसाद्रता द्रुततरं वातालयादीश्वरा इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अत तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरण सेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दया भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विजने कृपाते जाता चेत् किमिव नहि लभ्यन्तनुभृता मदीयत्क्लेशौघ प्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विधदते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस् स्मरण विरजो नारदमुखाः चरन्तीश स्वैरं सतत परिनिर्भातपरचित् सदानन्दाद्वैत प्रसर परिमग्ना किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमये अशेष क्लेशौघन् न खलु हृदि सन्देहकणिका न चेद्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचन प्रायमखिलम् भवद्भक्तिस्तावत् प्रमुख मधुरा त्वद्गुणरसात् किमप्यारूढाश्चेत् अखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थ्यमपरम् विधूयत् क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्र प्राप्तौ
करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूता दिव्यादिप्रसभचलिते मामकहृदि त्वदीयं तद्रूपम् परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुर्हर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहादीश त्वयि खलु परा चोऽपि सुखिनः भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मा कंसदमना किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थ प्रलपितः पुरक्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्त्युव्यक्तम् नतिनुतनिषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनम् भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।